गुरुभ्यो नमः श्रीमद्भगवद्गीता श्लोकमु इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः సర్గే పినోపజాయంతే ప్రళయేన వ్యథంతి చ ఈ జ్ఞానమును ఆశ్రయించిన వారు నన్ను చేరుకుంటారు వారు ప్రళయ సమయంలో నాశనం కారు మరియు సృష్టి సమయంలో మరలా జన్మించరు ఇదం ఇదం జ్ఞానముపాశ్రిత్య ज्ञानमुपाश्रित्य इदं ज्ञानमुपाश्रित्य इदं ज्ञानमुपाश्रित्य मम मम साधर्म्यमागताः साधर्म्यमागताः मम साधर्म्यमागताः मम साधर्म्यमागताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि सर्गेऽपि नोपजायन्ते नोपजायन्ते नो सर्गेऽपि नोपजायन्ते सर्गेऽपि नोपजायन्ते प्रलयेन प्रलयेन व्यथन्ति च व्यथन्ति च प्रलयेन व्यथन्ति च प्रलये न व्यथन्ति च सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च इदम् इदम् ज्ञानमुपाश्रित्य ज्ञानमुपाश्रित्य इदं ज्ञानमुपाश्रित्य इदं ज्ञानमुपाश्रित्य मम मम साधर्म्यमागताः साधर्म्यमागताः मम साधर्म्यमागताः मम साधर्म्यमागताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि सर्गेऽपि नोपजायन्ते नोपजायन्ते सर्गेऽपि नोपजायन्ते सर्गेऽपि नोपजायन्ते प्रलयेन प्रलयेन व्यथन्ति च व्यथन्ति च प्रलयेन व्यथन्ति च प्रलये न व्यथन्ति च सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च इदं ज्ञानमुपाश्रित्य इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च प्रलये व्यथन्ति च इदं ज्ञानमुपाश्रित्य इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च प्रलये न व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च सर्गेऽपि नोपजायन्ते प्रलये च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च सर्गेऽपि नोपजायन्ते प्रलये व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति चित्य मम साधर्म्यमागताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च सर्गे पिनोपजायन्ते प्रलयेन व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गे पिनोपजायन्ते प्रलयेन व्यथन्ति च सर्गे पिनोपजायन्ते प्रलयेन व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः ोपजायन्ते प्रलये न व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गे पिनोपजायन्ते प्रलये व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेपि नोपजायन्ते प्रलयेन व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गे पीनोपजायन्ते प्रलयेन व्यथन्ति च इदम् ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गे पीनोपजायन्ते प्रलयेन व्यथन्ति च सर्वम् श्रीकृष्णर्पणमस्तु